युधिष्ठिर बोले, समस्त जगत में एक ही देव कौन है? इस लोक में एक ही परम आश्रय स्थान कौन है, जिसका साक्षात्कार कर लेने पर जीव की अविद्या रूप हृदय ग्रंथि टूट जाती है और सारे संशय नष्ट हो जाते हैं। भीष्म जी ने कहा, स्थावर जंगम रूप संसार के स्वामी, ब्रह्मादि देवों के देव, देश काल और वस्तु से अपरिछिन्न, क्षर अक्षर से श्रेष्ठ पुरुषोत्तम का सहस्त्र नामों द्वारा निरंतर तत्पर रहकर गुण संकीर्तन करने से मनुष्य सब दुखों से पार हो जाता है तथा उसी विनाश रहित पुरुष का सब समय भक्ति से युक्त होकर पूजन करने से, उसी का ध्यान करने से तथा उसी प्रकार सहस्त्र नामों के द्वारा स्तवन और नमस्कार करने से पूजा करने वाला सब दुखों से छूट जाता है। जो नाम गुण के कारण प्रवृत्त हुए हैं उनमें से जो प्रसिद्ध हैं और मंत्र दृष्टा मुनियों द्वारा जो जहाँ तहाँ सर्वत्र भगवत कथाओं में गाए गए हैं, उस अचिंत्य प्रभाव महात्मा के उन समस्त नामों को पुरुषार्थ सिद्धि के लिए मैं वर्णन करता हूँ। ओम सच्चिदानंद स्वरूप विश्वम विष्णु वषट्कारः भूत भव्य भवत प्रभु भूतकृत भूतभृत भावः भूतात्मा भूत भावनः पूतात्मा परमात्मा मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञ अक्षरः योगः योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुः भूतादिः निधिरव्ययः संभवः भावनः भर्ता प्रभवः प्रभुः ईश्वरः स्वयंभू शंभुः आदित्यः पुष्कराक्षः महास्वनः अनादिनिधनः धाता विधाता धातुरुत्तमः अप्रमेयः ऋषिकेशः पद्मनाभः अमरप्रभुः विश्वकर्मा मनुः त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रतर्दनः प्रभूतः त्रिककुब्धाम पवित्रं मंगलम परम ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भः भूगर्भः माधवः मधुसूदन ईश्वरः विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमः दुराधर्ष कृतज्ञः कृतिः आत्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरः व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिः अच्युतः वृषाकपिः अमेयात्मा सर्वयोगविनिः श्रितः वसुः वसुमना सत्यः समात्मा असंमितः समः अमोघः पुंडरीकाक्षः वृषकर्मा वृषाकृतिः रुद्रः बहुशिराः बभ्रुः विश्वयोनिः शुचिश्रवः अमृतः शाश्वतस्थाणुः वरारोहः अपुनरावृत्तिस्थानरूप महातपाः सवर्गः सर्वविद्भानुः विश्वक्सेनः जनार्दनः वेदः वेदवित् अव्यङ्गः वेदाङ्गः वेदवित् कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दृष्टः चतुर्भुजः भ्राजिष्णुः भोजनं भोक्ता सहिष्णुः जगदादिजः अनघः विजयः जेता विश्वयोनिः पुनर्वसुः उपेन्द्रः वामनः प्रांशुः अमोघः शुचिः ऊर्जितः अतीन्द्रः संग्रहः सर्गः धृतात्मा नियमः यमः वेद्यः वैद्यः सदायोगी वीरः माधवः मधुः अतीन्द्रियः महामायः महोत्साहः महाबलः महाबुद्धिः महावीर्यः महाशक्तिः महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृक् महेश्वासः महीभर्तः श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दः गोविन्दः गोविन्दाम्पतिः मरीचिः दमनः हंसः सुपर्णः भुजगोत्तमः हिरण्यनाभः सुतपाः
पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक् सिंहः संधाता संधिमान् स्थिरः अजः दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुः गुरुत्तमः धाम सत्यपराक्रमः सत्यः निमिषः अनिमिषः स्रग्वी वाचस्पतिरुदारधीः अग्रणीः ग्रामणीः श्रीमान् न्यायः नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनः निवृत्तात्मा संवृत्तः संप्रमर्दनः अहसंवर्तकः वह्नि अनिलः धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृत् साधुः जह्नुः नारायणः नरः असंख्येयः अप्रमेयात्मा विशिष्टः शिष्टकृत् शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभः विष्णुः वृषपर्वा वृषोदरः वर्धनः वर्धमानः विविक्तः श्रुतिसागरः सुभुजः दुर्धरः वाग्मी महेन्द्रः वसुदः वसुः नैकरूपः बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरः मन्त्रः चन्द्रांशुः भास्करद्युतिः अमृतांशुद्भवः भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनः अनलः कामः कामकृत् कान्तः कामः कामप्रदः प्रभुः युगादिकृत् युगावर्तः नैकमायः महाशनः अदृश्यः व्यक्तरूपः सहस्रजित् अनन्तजित् इष्टः अविशिष्टः शिशेष्टः शिखण्डी नहुषः वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुः महीधरः अच्युतः प्रथितः प्राणः प्राणदः वासवानुजः अपां निधिः अधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरः धुर्यः वरदः वायुवाहनः वासुदेवः बृहद्भानुः आदिदेवः पुरन्दरः अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभः अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धि वृद्धः वृद्धात्मा महाक्षः गरुडध्वजः अतुलः शरभः भीमः समयज्ञः हविर्हरिः सर्वलक्षणालक्षण्यः लक्ष्मीवान् समितिञ्जयः विक्षरः रोहितः मार्गः हेतुः दामोदरः सहः महीधरः महाभागः अमिताशनः उद्भवः क्षोभणः देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनः गुहः व्यवसायः व्यवस्थानः संस्थानः स्थानदः ध्रुवः परर्धिः परमस्पष्टः तुष्टः पुष्टः सुभेक्षणः रामः विरामः विरतः मार्गः नेयः नयः अनयः वीरः शक्तिमतां श्रेष्ठः धर्मः धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तः वायुः अधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रह उग्रः संवत्सरः दक्षः विश्रामः विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थः अनर्थः महाकोशः महाभोगः महाधनः अनिर्विण्णः स्थविष्ठः अभूः धर्मयूपः महामखः नक्षत्रनेमिः नक्षत्री क्षमः क्षामः समीहनः यज्ञः इज्यः महेज्यः क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा ज्ञानमुत्तमं सुव्रतः सूक्ष्मः सुमुखः सुघोषः सुखदः सुहृत् मनोहरः जितक्रोधः
वीरबाहुः विदारणः स्थापनः स्वापनः स्ववशः व्यापी नैकात्मा नैककर्मकृत् वत्सरः वत्सलः वत्सी रत्नगर्भः धनेश्वरः धर्मगुप्त धर्मकृत् धर्मी सत् असत् क्षरम् अक्षरम् अविज्ञाता सहस्त्रांशुः विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहः भूतमहेश्वरः आदिदेवः महादेवः देवेशः देवभृत् देवभृत् गुरुः उत्तरः गोपतिः गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृत् भोक्ता कपीन्द्रः भूरिदक्षिणः सोमपः अमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयः जयः सत्यसन्धः दाशार्हः सात्वानां पतिः जीवः विनयिता साक्षी मुकुन्दः अमितविक्रमः अम्भोनिधिः अनन्तात्मा महोदधिशयः अन्तकः अजः महार्हः स्वाभाव्यः चितामित्रः प्रमोदनः आनन्दः नन्दनः नन्दः सत्यधर्मः त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञः मेदिनीपतिः त्रिपदः त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृतः कृतान्तकृत् महावराहः गोविन्दः सुषेणः कनकाङ्गदी गुह्यः गभीरः गहनः गुप्तः चक्रगदाधरः वेधाः स्वाङ्गः अजितः कृष्णः दृढः सङ्कर्षणोऽच्युतः वरुणः वारुणः वृक्षः पुष्कराक्षः महामनाः भगवान् भगः आनन्दी वनमाली हलायुधः आदित्यः ज्योतिरादित्यः सहिष्णुः गतिसत्तमः सुधन्वा खण्डपरशुः दारुणः द्रविणप्रदः दिवः स्पृक् सर्वदृग्व्यासः वाचस्पतिरयोनिजः त्रिसामा सामगः सामः साम निर्वाणं भेषजं भिषक् सन्न्यासकृत् शमः शान्तः निष्ठा शान्तिः परायणं शुभाङ्गः स्रष्टा कुमुदः कुवलेशयः गोहितः गोपतिः गोप्ता वृषभाक्षः वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमतांवरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः शतानन्दः नन्दी ज्योतिर्गणेश्वरः विजितात्मा अविधेयात्मा सत्कीर्तिः छिन्नसंशयः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयः भूषणः भूतिः विशोकः शोकनाशनः अर्चिष्मानः अर्चिष्मान् अर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धः अप्रतिरथः प्रद्युम्नः अमितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्यवपुः विष्णुः वीरः अनन्तः धनञ्जयः ब्रह्मण्यः ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मवित् ब्राह्मणः ब्रह्मी ब्रह्मज्ञः ब्राह्मणप्रियः महाक्रमः महाकर्मा महातेजाः महोरगः महाक्रतुः महायज्वा महायज्ञः महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोता रणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिः अनामयः मनोजवः तीर्थकरः वसुरेताः वसुप्रदः वासुदेवः वसुः वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनः यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासः वासुदेवः सर्वासुनिलयः अनलः दर्पः दर्पदः दृप्तः दुर्धरः अपराजितः विश्वमूर्तिः महामूर्तिः दीप्तमूर्तिः अमूर्तिमान् अनेकमूर्तिः
अव्यक्तः शतमूर्तिः शताननः एकः नैकः सवः कः किं यत् तत् पदमनुत्तमं लोकबन्धुः लोकनाथः माधवः भक्तवत्सलः सुवर्णवर्णः हेमांगः वरांगः चन्दनांगदी वीरः विषमः शून्यः घृताशीः अचलः चलः अमानी मान्यः लोकस्वामी त्रिलोकधृक् सुमेधा मेधजः धन्यः सत्यमेधा धराधरः तेजोवृषः द्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहः निग्रहः व्यग्रहः नैकशृङ्गः गदाग्रजः चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदवित् एकपात् समावर्तः निवृत्तात्मा दुर्जयः दुरतिक्रमः दुर्लभः दुर्गमः दुर्गः दुरावासः दुरारिः शुभांगः लोकसारंगः सुतंतुः तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुन्दः रत्ननाभः सुलोचनः अर्कः वाजसनः श्रृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुः अक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदः महागर्तः महाभूतः महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनः अनिलः अमृतासः अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धिः शत्रुजित् शत्रुतापनः न्यग्रोधः उदुम्बरः अश्वत्थः चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिः अचिन्त्यः अनघः भयकृत् भयनाशनः अणुः बृहत् कृशः स्थूलः गुणभृत् निर्गुणः महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशः वंशवर्धनः भारभृत् कथितः योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णः वायुवाहनः धनुर्धरः धनुर्वेदः दण्डः दमयिता दमः अपराजितः सर्वसहः नियन्ता अनियमः अयमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हः अर्हः प्रियकृत् प्रीतिवर्धनः विहाय सगतिः ज्योतिः सुरुचिः हुतभुक् विभुः रविः विरोचनः सूर्यः सविता रविलोचनः अनन्तः हुतभुक् भोक्ता सुखदः नैकजः अग्रजः अनिर्विण्णः सतामर्षि लोकाधिष्ठानम् अद्भुतः सनातनतमः कपिलः कपिः अप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्तिः स्वस्तिभुक् स्वस्तिदक्षिणः अरौद्रः कुण्डली चक्री विक्रमी ऊर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशलः दक्षः दक्षिणः क्षमिणां वरः विद्युत्तमः वीतभयः पुण्यश्रवणकीर्तनः उत्तारणः दुष्कृतिः पुण्यः दुःस्वप्ननाशनः वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः अनन्तरूपः अनन्तश्रीः जितमन्युः भयापहः चतुरश्रः गभीरात्मा विदिशः व्यादिशः दिशः अनादिः भूर्भुवः लक्ष्मीः सुवीरः रुचिरांगदः जननः जनजन्मादिः भीमः भीमपराक्रमः आधारनिलयः अधाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्ववित् एकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुः तारः सविता प्रपितामहः यज्ञः यज्ञपतिः
यज्वा यज्ञांगः यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यम् अन्नम् अन्नादः आत्मयोनिः स्वयं जातः वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शंखभृत् नंदकी चक्री शारंगधन्वा गदाधरः रथांगपाणिः अक्षोभ्यः सर्वप्रहरणायुधः। जो मनुष्य इस विष्णु सहस्त्र नाम का सदा श्रवण करता है और जो प्रतिदिन इसका कीर्तन या पाठ करता है, उसका इस लोक में तथा परलोक में कुछ अशुभ नहीं होता। जो पुरुष परम श्रेय और सुख पाना चाहता हो, वो भगवान व्यास जी के कहे हुए इस विष्णु सहस्त्र नाम स्तोत्र का पाठ करे, जो विश्व के ईश्वर, जगत की उत्पत्ति, स्थिति और विनाश करने वाले जन्म रहित कमल लोचन भगवान विष्णु का भजन करते हैं, वे कभी पराभव नहीं पाते।